लक्ष्मीकान्तं तुभ्यं नमामि। हे शान्ताकारं तुभ्यं नमामि। तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय। हे लक्ष्मीकान्तं तुभ्यं नमामि। हे शान्ताकारं तुभ्यं नमामि। तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय तुभ्यं नमामि नारायण।